क्रमप्राप्तं धर्मभूतज्ञानं निरूप्यते। स्वंवित् स्वयं प्रकाशत्वे सति अचेतनद्रव्यत्वे सति सविषयत्वं। स्वयं प्रकाशाचेतनद्रव्यत्वे सति विषयित्वम्। विभुत्वे सति प्रभावद्रव्यगुणात्मकत्वम्। अर्थप्रकाशो बुद्धिरित्यादि तल्लक्षणम्। तद्धर्मभूतज्ञानम् ईश्वरस्य नित्यानां च सर्वदा नित्यमेव विभु च। बद्धानां तिरोहितं मुक्तानां पूर्वं तिरोहितम् अनन्तर आविर्भूतम्। ननु ज्ञानस्य नित्यत्वे ज्ञानमुत्पन्नं ज्ञानं नष्टम् इति व्यवहारः कथमिति चेत् तदुच्यते। ज्ञानस्य संकोचविकासावस्थामादाय तत्सम्भवात् धृतेः पादात् यथोदकं क्षरति। ज्ञानमपि इन्द्रियद्वारा निःसृत्यार्थेन सन्निकृष्यते। बहिकन्दलसङ्कोचविकासौ। चलो बोलो भगत। अथ क्रमप्राप्तं धर्मभूतज्ञानं निरूप्यते। संवित् स्वयं प्रकाशत्वे सत्यचेतनद्रव्यत्वे सति सविषयत्वं। स्वयं प्रकाशाचेतनद्रव्यत्वे सति विषयित्वं। विभुत्वे सति प्रभाववद्द्रव्यगुणात्मकत्वम्। अर्थप्रकाशको बुद्धिरित्यादि लक्षणं। तद्धर्मभूतज्ञानम् ईश्वरस्य नित्यानां च सर्वदा नित्यमेव विभू च। बद्धानां तिरोहितं मुक्तानां पूर्वं तिरोहितम् अनन्तरम् आदि विभुत्वं। ननु ज्ञानस्य नित्यत्वे ज्ञानमुत्पन्नं ज्ञानं नष्टम् इति व्यवहारः कथमिति चेत् तदुच्यते। ज्ञानस्य संकोचविकासावस्थामादाय तत्सम्भवात् द्युतेः पादाद्यथोदकं क्षरति। तथा ज्ञानम् अपि इन्द्रियद्वारा निःसृत्यार्थेन सन्निकृष्यते। अहि कुंडलवत् संकोच विकासौ। अथ क्रमप्राप्तं धर्मभूतज्ञानं निरूप्यते। क्रमप्राप्तं धर्मभूतज्ञानं निरूप्यते। तो क्रमप्राप्तम् इत्युक्ते यथा वयं जानीमः सर्वं पदार्थजातं प्रमाणप्रमेयभेदेन द्विधा भिन्नं। तो प्रमाणानि त्रीण्येव। तो त्रीणि प्रमाणानि प्रत्यक्ष अनुमान शब्दः। तो क्रमशः निरूपणं श्रीनिवासाचार्यः करोति। प्रथमे अवतारे प्रत्यक्षप्रमाणस्य निरूपणं कृतं, द्वितीये अनुमानस्य, तृतीये शब्दप्रमाणं। तो सर्वं पदार्थजातं प्रमाणप्रमेय। तो चतुर्थः प्रमेयः। प्रमेयं द्विविधं, द्रव्यम् अद्रव्यं। द्रव्यं द्विविधं, जडम् अजडं। जडं च द्विविधं, प्रकृतिः। तो चतुर्थे अवतारे प्रकृतेः निरूपणं। जडं द्विविधं, प्रकृतिः कालः। तो पंचमे अवतारे कालस्य निरूपणं कृतम्। अजडं च द्विविधं, पराग प्रत्यक् चेत् परागपि द्विधा। धर्मभूतज्ञानं परागपि द्विधा। नित्यविभूतिः धर्मभूतज्ञानं च। तो षष्ठे अवतारे नित्यविभूतेः निरूपणं कृतं। तो अनेन क्रमेण इदानीं किं प्राप्तं? धर्मभूतज्ञानं। तो नित्यविभूतेः निरूपणान्ते इदानीं क्रमशः धर्मभूतज्ञानस्य निरूपणं क्रियते। तो तत्र धर्मभूतज्ञानस्य लक्षणं किम् अस्ति? तो पश्यन्तु, तत्र चत्वारि लक्षणानि प्रोक्तानि वर्तते धर्मभूतज्ञानस्य। प्रथमं लक्षणमस्ति संवित् स्वयं प्रकाशत्वे सति अचेतनद्रव्यत्वे सति सविषयत्वम्। द्वितीयं लक्षणं वर्तते स्वयं प्रकाशाचेतनद्रव्यत्वे सति विषयित्वम्। तृतीयं लक्षणं वर्तते विभुत्वे सति प्रभावद्रव्यगुणात्मकत्वम्। चतुर्थं लक्षणं वर्तते अर्थप्रकाशो बुद्धिः।
इत्यादि तन्लक्षणम्। अत्र चत्वारि लक्षणानि प्रोक्तानि, परन्तु अनेकानि लक्षणानि भवितुम् अर्हन्ति धर्मभूतज्ञानस्य। तो धर्मभूतज्ञानम् इत्युक्ते किं? बुद्धिः। धर्मभूतज्ञानम् इत्युक्ते बुद्धिः। तमरो ऑडियो છે। धर्मभूतज्ञानम् इत्युक्ते बुद्धिः। तो संवित्, संवित् शब्दस्य अर्थ एव बुद्धिः भवति। संवित्, धिषणा, शेमुषी, तो इत्यादि अनेकानि नामानि सन्ति बुद्धेः। એ આજ અવતારમાં આવવાના છે, કેટલા કેટલા નામ છે। तो धर्मभूत ज्ञानमपि संवित् वर्तते, बुद्धिः वर्तते, ज्ञानमस्ति। पश्यन्तु, अजडं द्विविधम् इति आसीत्, पराक् प्रत्यक् चेत्। प्रत्यक्षेति। तो पराक् इत्यस्य लक्षणम् अस्माभिः कृतम् आसीत्। पराक् नाम स्वयं प्रकाशत्वे सति अचेतनत्वम्। पराक् तत्त्वस्य परस्मा एव भासमानत्वम्। पराक् तत्त्वस्य किं लक्षणं? षष्ठे अवतारे आगतं। पराक्, पराक् लक्षणं प्रकाशत्वे सति स्वस्मै भासमानत्वम्। तत् प्रत्यक् वर्तते, स्वस्मै भासमानत्वम्। स्वयं प्रकाशत्वे सति परस्मा एव भासमानत्वम्। तत्र शुद्धसत्त्व धर्मभूतज्ञान साधारण लक्षणं पराक्त्वे सति अजडत्वम्। तत्तु स्वयं प्रकाशत्वे सति परस्मा एव भासमानत्वम्। एतदागतमासीत् खलु? हा गुरुजी। कण्ठस्थं नास्ति, अतः वदन्तुं न शक्यते। पश्यतु, तदानीमपि मया प्रोक्तमासीत्, ग्रन्थेपि प्रोक्तमासीत्। पराक् इत्यस्य किं लक्षणं भवति? स्वयं प्रकाशमानं वर्तते, परन्तु परस्मै एव भासते अथवा भासयति। स्वयं प्रकाशमानं, सूर्यः स्वयं प्रकाशमानः, परन्तु किं सः सूर्यः अन्यान् पदार्थान् एव भासयति, प्रकाशयति, अथवा आत्मानम् अपि प्रकाशयति। खाली मोढું કેમ હલાવો? નથી ગુરુજી, એવું સમજાતું નથી? ના, એ જડ છે ને એટલા માટે બીજો પરસ્મય ભાસમાનત્વમ ન દૃશ્યતે। એટલે હું તમને જે કહું છું એ સમજાય છે? મેં એક પ્રશ્ન પૂછ્યો, એનો જવાબ તમારે દેવાનો। ના, શું ના? નથી દેવો? ના, ફરીથી પ્રશ્ન પૂછો ને ગુરુજી। सूर्यः स्वयं प्रकाशमानः वर्तते, सः सूर्यः केवल अन्यान् पदार्थान् एव प्रकाशयति अथवा आत्मानमपि प्रकाशयति? अन्यन् पदार्थम् एव प्रकाशयति। आत्मानं न प्रकाशयति सूर्यः। न। तो सूर्य दर्शन करवा माटे टॉर्च राखो છો? सूर्य उग्यो કે નહીં જોઈ લઈએ? ના। તો કેમ કહો છો કે બીજાને જ પદાર્થને બતાડે છે? हेलो। हाँ गुरुजी। तो एम केम કહો છો તમે? समझाय છે કે ન સમજાતું? સમજાય છે ગુરુજી। તો કેમ મૂંઝાઈ ગયા? सूर्यः स्वयं प्रकाशमानः वर्तते, परन्तु आत्मानम् अपि प्रकाशयति। परन्तु पराक् तत्त्वं यद् वर्तते तत् कीदृशं? स्वयं प्रकाशं वर्तते, परन्तु आत्मानं प्रकाशमानं न भवति, आत्मानं न प्रकाशयति। यथा नित्य विभूतिः। तो नित्य विभूतिः स्वयं प्रकाशमाना वर्तते, परन्तु आत्मानं न प्रकाशयति, परमात्मानं प्रकाशयति। अवगतम्? हाँ। तद्वदेव
धर्मभूतज्ञानमपि तथैव अस्ति। स्वयं प्रकाशमानं परन्तु परस्मै पदार्थाय एव भासयति, अन्यान् पदार्थान् एव भासयति। बुद्धिः आत्मानं न प्रकाशयति, प्रकाशयति। न। पश्यतु, मम बुद्धिः एतादृशी वर्तते इति वक्तुं शक्यते, न। परन्तु सा बुद्धिः एतादृशान् ग्रन्थान् अवगमयति, प्रकाशयति, परन्तु आत्मानं न प्रकाशयति। तो पराक् तत्त्वस्य एतत् लक्षणमस्ति। शुद्धसत्त्वस्य अर्थात् नित्यविभूतेः एवं च धर्मभूतज्ञानस्य एतत् साधारणलक्षणं विद्यते। स्वयं प्रकाशमानत्वे सति परस्मा एव भासमानत्वम्, एतत् साधारणलक्षणम्। अवगतम्? हाँ। परन्तु धर्मभूतज्ञानं तस्मात् भिन्नं वर्तते, शुद्धसत्त्वात् भिन्नम् अस्ति। तो तत्र भिन्नत्वं किम् अस्ति तत्र वर्तते। भिन्नत्वं किं विद्यते तत् लक्षणे वयं द्रष्टुं शक्नुमः। तो लक्षणं किं वदति अत्र? स्वयं प्रकाशमानत्वे सति अचेतनद्रव्यत्वे सति सविषयत्वं। बुद्धिः द्रव्यं वर्तते परन्तु चेतनद्रव्यं नास्ति। बुद्धौ चैतन्यम् अनुभूयते, न। चैतन्यम् अस्ति परन्तु न अनुभूयते। ज्ञायते? चैतन्यः जीवः, तो जीवे विद्यमाना बुद्धि वर्तते, अतः चैतन्यं तत्र अनुभूयते, परन्तु चैतन्यं बुद्धौ नास्ति। ज्ञायते? हाँ। तो स्वयं प्रकाशत्वे सति अचेतनद्रव्यत्वे सति सविषयत्वम् एवं च बुद्धिः धर्मभूतज्ञानं विषयरहितं कदापि न भवति। विषयरहितं कदापि ज्ञानं भवति न। अतः उक्तमत्र विषयेण सहितं सविषयत्वं। केवल स्वयं प्रकाशत्वम् इति लक्षणं कुर्मः तो शुद्धसत्त्वे नित्यविभूतौ अतिव्याप्तिः भवति। अचेतनद्रव्यत्वम् अपि केवलं वदामः तो साधारणपदार्थे एतस्यां दूरवाण्याम् अतिव्याप्तिः भवति, यतोहि एतदपि अचेतनद्रव्यम्। केवलं सविषयत्वम् इति वदामः तो सर्वोपि विषयः, सर्वोपि पदार्थः सविषय एव भवति, तो पदार्थादिषु अतिव्याप्तिः भवति। अतः तन्निवारणाय विशेषणदलानि अत्र निर्लिखितानि वर्तन्ते। स्वयं प्रकाशत्वे सति अचेतनद्रव्यत्वे सति सविषयत्वम्। आમાં બે વિશેષણ દળ છે, પણ એને એકમાં ભેગું કરવું હોય તો બીજું લક્ષણ એના જેવું જ કરી દીધું। स्वयं प्रकाश अचेतनद्रव्यत्वे सति विषयीत्वम्। विषयः यस्य अस्ति इति विषयी, विषयः यस्य अस्ति इति विषयी। विषयः वर्तते यस्य सः विषयी। ज्ञानं यस्य अस्ति इति ज्ञानी, धनं यस्य अस्ति इति धनी, शंखः यस्य अस्ति इति शंखी, चक्री, गदी, वनमाली, तो विषयी। विषयः यस्य अस्ति इति विषयी। अवगतम्? हाँ। तो स्वयं प्रकाश अचेतन द्रव्यत्वे सति विषयीत्वम्। पश्यतु, द्वितीयं लक्षणं वर्तते विभुत्वे सति प्रभावत् द्रव्यगुणात्मकत्वम्। एतस्मिन् लक्षणे स्वारस्यं वर्तते। पश्यतु, यत् द्रव्यं भवति तत् अद्रव्यं न भवति।
यद् अद्रव्यं भवति तद् द्रव्यं न भवति, एतत् सामान्यं वर्तते। तो अद्रव्यं नाम गुणः, अवगतम्? हाँ। अद्रव्यं नाम गुणः। तो अद्रव्यं नाम गुणः। पश्यतु, धर्मभूतज्ञानं द्रव्यरूपमपि वर्तते, गुणरूपमपि अस्ति। अत्र स्वारस्यमस्ति, एतदस्माभिः अवगन्तव्यम्। द्रव्यरूपं भवति चेत् गुणरूपं न भवति, गुणरूपं भवति चेत् द्रव्यरूपं न भवति। यतो हि चतुर्थे अवतारे अस्माभिः अधीतं द्रव्यस्य लक्षणं। चतुर्थे अवतारे किम् अस्ति? गुणाश्रयरूपा द्रव्यः। अवस्थाश्रयं द्रव्यम्। अवगतम्? हाँ गुरुजी। उपादानं द्रव्यम्, अवस्थाश्रयम् उपादानं। स्मर्यते? हाँ गुरुजी। गुणाश्रयमपि वर्तते, गुणाश्रयमपि अस्ति, नास्ति इति न वदामि, तदपि लक्षणं वर्तते। तो द्रव्यस्य लक्षणं गुणम् आश्रित्य द्रव्यं तिष्ठति। तो गुणाः कुत्र आश्रिताः भवन्ति? द्रव्यादिषु गुणाः आश्रिताः भवन्ति। तो गुणाः द्रव्यादिषु आश्रिताः भवन्ति, द्रव्येषु आश्रिताः भवन्ति। तो गुणः द्रव्यं न, एवं च द्रव्यं गुणः न। तो धर्मभूतज्ञानं द्रव्यमपि वर्तते, गुणमपि वर्तते, तत् कथं वक्तुं शक्यते? तो तत्र एकम् उदाहरणं दत्तं, पश्यतु। किम् उदाहरणमस्ति? प्रभावत्। उदाहरणं किमस्ति? प्रभावत्। प्रभा इति उदाहरणं। तो प्रभावत्, प्रभा नाम सूर्यप्रकाश आवे। हाँ, सूर्यस्य प्रकाशः, प्रभा नाम प्रकाशः। तो प्रकाशः द्रव्यरूपोऽपि भवति, गुणरूपोऽपि भवति। कथं भवति? द्रव्यरूपं, द्रव्यस्य लक्षणं वर्तते उपादानं द्रव्यम्, अवस्थाश्रयम् उपादानम्। तो प्रकाशे अवस्था यदि आश्रिता वर्तते चेत् तद् द्रव्यरूपं भवति। तो प्रकाशे अवस्थादिकं भवति खलु। प्रकाशस्य शीतावस्था, उष्णावस्था, तो अवस्थाः भिन्नाः भिन्नाः भवन्ति, परन्तु अतः सः द्रव्यरूपो भवति। एवं च सः प्रकाशः सूर्यम् आश्रित्य तिष्ठति, अतः सूर्यस्य गुणः। तो यदा सूर्यस्य गुणः प्रकाशः अन्यान् पदार्थान् प्रकाशयति तदानीं सः द्रव्यरूपो भवति। तो स एव द्रव्यरूपः यदा पुनः सूर्यं प्रति अस्तं गच्छति तदानीं सः प्रकाशः सूर्यस्य गुणः। अवगतम्? हाँ। तद्वदेव ज्ञानमपि आत्मनः गुणः, परन्तु आत्मनः गुणः ज्ञानम् अन्यान् पदार्थान् यदा प्रकाशयति तदानीं द्रव्यरूपो भवति। अवगतम्? हाँ गुरुजी। तो ज्ञानं कीदृशं वर्तते? विभू वर्तते, सर्वत्र व्याप्तम् अस्ति। ज्ञायते? सत्यं खलु? हाँ। यं पदार्थं वयं न जानीमः तत्रापि ज्ञानम् अस्ति। ज्ञानं तो अस्ति एव। ख्याल आवे छे? हाँ। सर्वत्र व्याप्तं ज्ञान। जो ज्ञान बधी जग्याए व्याप्त ना होत तो આપણને બાહ્ય વિષયોમાં ક્યારે આકર્ષણ જ ન થાય। तत्र ज्ञानम् अस्ति अतः आकर्षणं वर्तते। ज्ञायते? संसारेऽपि ज्ञानम् अस्ति। ज्ञायते? स्त्री पुरुषादिषु आकृष्टा भवति, पुरुषः स्त्रियादिषु आकृष्टः भवति। तो तत्रापि ज्ञानम् अस्ति अतः आकृष्टः अभवत्।
किं ज्ञानम् अस्ति एतन्न कर्तव्यं तद् ज्ञानम् ज्ञायते तो ज्ञानं विभुत्वे सति प्रभावत् द्रव्य गुणात्मकत्वम् अवगतम् हाँ गुरुजी तो चतुर्थं लक्षणं वर्तते अर्थप्रकाशो बुद्धिः बुद्धिः किं करोति अर्थं पदार्थं प्रकाशयति अर्थप्रकाशो बुद्धिरित्यादि तल्लक्षणम् तद्धर्मभूतज्ञानम् ईश्वरस्य नित्यानां च सर्वदा नित्यमेव विभु च तद्धर्मभूतज्ञानं कीदृशं वर्तते ईश्वरस्य नित्यानां च सर्वदा नित्यमेव विभु च ईश्वरस्य ज्ञानमपि नित्यमस्ति विभु वर्तते नाम ईश्वरस्य ज्ञानं सर्वत्र व्याप्तं वयं वदामः तन की जाने मन की जाने जाने चित की चोरी उसके हाथ से कहाँ छुपाओ जिसके हाथ में डोरी इति वयं वदामः खलु तो परमात्मा सर्वं जानाति सः सर्वज्ञः वयम् अल्पज्ञाः केवल ईश्वर एव सर्वज्ञः तथा न नित्यमुक्ताः ये सन्ति तेपि सर्वज्ञाः तो तद्धर्मभूतज्ञानम् ईश्वरस्य नित्यानां च सर्वदा नित्यमस्ति ज्ञायते सर्वदा सः नित्यमुक्तः पृथिव्याम् अवतरति तदानीमपि तस्मिन् ज्ञानं नित्यमेव वर्तते अवगतम् इदानीं प्रश्नः सर्वदा नित्यं विभुः तो बद्धानां जीवानां कीदृशं वर्तते तो बद्धानां ज्ञानं तिरोहितं वर्तते नास्ति इति न प्रोक्तं पश्यतु तिरोहितं नास्ति इति न प्रोक्तं बद्धानामपि ज्ञानं तु अस्ति एव परन्तु ज्ञानं कीदृशं तिरोहितम् आच्छादितं पिहितम् अवगतम् तो मुक्तानां कीदृशी स्थितिः तो मुक्तानां पूर्वं तिरोहितम् अनन्तरम् आविर्भूतम् तो मुक्तानां कृते पूर्वं तिरोहितम् आसीत् अनन्तरं शनैः शनैः साधनदशायां सिद्धिप्राप्तिवेलायां ज्ञानम् आविर्भवति उत्पन्नं भवति मुक्तानां पूर्वं तिरोहितम् अनन्तरम् आविर्भूतम् इदानीं प्रश्नः भवद्भिः प्रोक्तं ज्ञानं नित्यं वर्तते तो ज्ञानम् उत्पन्नं ज्ञानं नष्टम् इति व्यवहारः कथम् तो तत्र प्रतिपाद्यते ज्ञानस्य संकोच विकासावस्थामादाय तत्संभवात् ज्ञानं यदि संकुचितं भवति चेत् ज्ञानं नष्टं तदेव ज्ञानं विकसितं भवति चेत् ज्ञानम् उत्पन्नं ज्ञानं नित्यमेव वर्तते तो तत् नष्टम् अभवत् तो नष्टम् अभवत् इत्युक्ते ज्ञानं संकुचितं जातम् अरे यार મને બધું ભૂલાઈ ગયું તો इति वयं वदामः खलु तो ज्ञानं न नष्टं परन्तु ज्ञानं संकुचितं जातं મને યાદ છે હજુ ભલે 10 વર્ષ પહેલાની વાત હોય તો પણ तो ज्ञानं तथैव रक्षितं वर्तते विकसितम् अस्ति न संकुचितं तो ज्ञानम् उत्पन्नं ज्ञानं नष्टम् इति व्यवहारः संकोच विकासावस्थाम् आदाय तत्संभवति अवगतम् कथं धृतेः पादात् यथोदकं क्षरति विकसितं भवति तदस्माभिरवगन्तम् अवगतं परंतु ज्ञानं संकुचितं जातं एक वखत विकास થઈ જાય કમળના ફૂલનો એક વખત વિકાસ થઈ જાય તો સંકોચ થાય છે પાછો ના તો જ્ઞાનનો વિકાસ થયા પછી પાછો સંકોચ થાવો એ કઈ રીતે સંભવે છે એ પ્રશ્ન છે તો કે છે ધૃતેઃ પાદાદ यथा ઉદકમ क्षरति ધૃતિઃ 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 નામ પેલાના જમાનામાં ચામડાની થેલી બનાવતા ક્યાંક બહાર જાય તે ચામડાની થેલી બનાવે એમાં પાણી ભરતા પેલા વાસણ ભંભલી તો માટીની બનાવે પણ જ્યારે માટીની કોઈ એવી કલ્પના નહોતી ત્યારે ચામડાની થેલી બનાવતા સુકાઈ જાય ચામડું એમાંથી બધે એને બરાબરનું પકાવી નાખે અને પછી એને સીવે એટલે એમાં ગંધ ન આવે પકાવ્યું હોય ને અને અગ્નિમાં તપી જાય એટલે શુદ્ધ થઈ જાય
અગ્નિમાં તપેલી વસ્તુ હંમેશા શુદ્ધ હોય. એટલે તસ્માત જલપાનમ અપી કર્તુમ શક્ય. આ બધા યુદ્ધ કરવા જતા તો શું કરતા? ભંભલી લઈને જાય સાથે, તો ફૂટી જાય તરત. તો ધૃતિ નિર્મીયતે સ્મ. ચામડાની થેલી સાંધે, પણ એ તો સાંધેલી હોય, એટલે એનું જે નીચેનો ભાગ હોય ત્યાં તો જ્યાં વણાક વાયરો હોય ત્યાં તો સેજ કાણું રહી ગયું હોય જ, તો એમાં ટીપું ટીપું પાણી નીકળતું રહે. તો ધૃતે પાદાત યથા ઉદકમ ક્ષરતિ. ઉદકમ નામ જલમ. તો જ્ઞાનમપી તદ્વદેવ ક્ષરતિ. કથમ ક્ષરતિ જ્ઞાનમ? ઇન્દ્રિય દ્વારા. ઇન્દ્રિય દ્વારા નિસૃત્ય અર્થેન સહ સન્નિકૃષ્યતે. અર્થેન સહ આકૃષ્યતે, સન્નિકૃષ્યતે. એ ભૂલી જાય વ્યક્તિ કે હું કોણ છું. ઇન્દ્રિય દ્વારા એ જ્ઞાન પછી જતું રહે છે, સંકુચિત થઈ જાય છે. ખ્યાલ આવે છે? કઈ રીતે? તો અહી કુંડલવત સંકોચ વિકાસો. અહી નામ સર્પ. સર્પસ્ય કુંડલમ એતत् તસ્ય કુંડલમ વર્તતે. તો તत् કુંડલમ સંકુચિતમ ભવતિ વિકસિતમ ભવતિ, સંકુચિતમ ભવતિ વિકસિતમ ભવતિ, સંકુચિતમ ભવતિ વિકસિતમ ભવતિ. તદ્વત જ્ઞાનસ્ય સંકોચ વિકાસઃ ભવતિ. અવગતમ? હા. ચાલો એકવાર બોલો પેરેગ્રાફ. અથ ક્રમપ્રાપ્તં ધર્મભૂત જ્ઞાનમ નિરૂપ્યતે સંવેદ સ્વયં પ્રકાશત્વે સતિ અચેતન દ્રવ્યત્વે સતિ સવિષયત્વં. સ્વયં પ્રકાશ અચેતન દ્રવ્યત્વે સતિ વિષયિત્વં. વિભુત્વે સતિ પ્રભાવ દ્રવ્ય ગુણાત્મકત્વં. अर्थ प्रकाश बुद्धिरित्यादि तल्लक्षणं. तद्धर्मभूत ज्ञानम ईश्वरस्य नित्यानां च सर्वदा नित्यमेव विभूच बद्धानां तिरोहितं मुक्तानां पूर्वतिरोहितं अनन्तरम् आविर्भूतं. ननु ज्ञानस्य नित्यत्वे ज्ञानम् उत्पन्नं ज्ञानं नष्टमिति व्यवहारः कथम् इति चेत् तदुच्यते ज्ञानस्य संकोच विकासावस्थामादाय तत्सम्भवात् द्युतेः पादाद्यथोक्तं क्षरति. तथा ज्ञानमपि इन्द्रियद्वारा निःसृत्यार्थेन निसन्निकृष्यते. अहि कुण्डलवत् संकोच विकासौ. અવગતમ? હા ગુરુજી, ઓલું થોડુંક જોવું પડશે ફરીથી, પરાગ અને પ્રત્યજ્ઞાન એના બધાના લક્ષણો અને બધું. આજે આપણે આટલું જ રાખવાનું છે, તમે જોઈ રાખજો. હા ગુરુજી. કારણ કે આગળનો વિષય થોડો લાંબો છે, એટલે એ આપણે નિરાતે પછી લેશું. નિરાતે એટલે કાલે. બરાબર? હા ગુરુજી.